ஸ்ரீ குருபியூ நக அனைவருக்கும் நமஸ்காரம் இன்று மகாலயத்தில் வரும் அவிதவா நவமி இன்று புனர் பூசமும் நவமியும் இணைகிறது மிக மிக விசேஷம் இந்த தினத்தில் ரக்ஷா மந்திரம் இல்லத்தில் ஒழிப்பது நற்பலன்களை தரும் பரம பவித்திரமான இந்த ராமரக்ஷா கவச்சமானது சிவபெருமானால் புத கௌஷிக முனிவருக்கு மானசீகமாக உபதேசம் செய்ததாக சொல்லப்படுறது கேட்டதை எல்லாம் கற்பக விரட்சமாய் உள்ள ராமபிரானது இந்த ஸ்தோத்திரத்தை சொல்ல நமது நியாயமான விருப்பங்களை வேண்டுதல்களை நிறைவேற்றுவார் ராமபிரான் அப்படின்னு இந்த ஸ்தோத்திரத்தோட பல பலஸ்ருதியில் சொல்லப்பட்டிருக்கு வாய்ந்த இந்த ராமரக்ஷா மந்திரத்தை சொல்பவர்கள் நீண்ட ஆயுள் ஆரோக்கியத்துடன் மகிழ்ச்சியாக வெற்றி மற்றும் வினயத்துடன் கூடிய புத்திர பௌத்திர பாக்கிய வாழ்வாங்கு வாழ்வார்கள் இதை சொல்பவரை எந்த துஷ்ட சக்திகளும் அண்டாது துஷ்ட சக்திகளால் ஏறெடுத்தும் பார்க்க முடியாதாம் இவர்களை அவ்வளவு புண்ணிய சக்தி வாய்ந்த மந்திரம் இந்த ராம மந்திரம் அவர்களது பாபங்கள் அனைத்தும் அழியுமாம் இறுதியில் அவர் மோட்சத்தை அடைவர் இதை தொடர்ந்து தினமும் மனப்பாடமாக சொல்வதால் எப்பேற்பட்ட துன்பங்களிலிருந்தும் இடர்களிலிருந்தும் காப்பாற்றுமாம் அனைத்து விதமான சாதனைகளும் அவர்கள் வசம் வந்து சேரும் எடுத்த காரியத்தில் வெற்றி உண்டாகும் வஜ்ராயுதத்திற்கு ஒப்பான இந்த ஸ்தோத்திரத்தை சொல்பவரின் வார்த்தைகள் கட்டளைகள் போல் எந்த விதமான எதிர்ப்பும் இல்லாமல் நிறைவேற்றப்படும் வெற்றியும் புண்ணியமும் அவர்களை வந்து சேரும் அஸ்வமேதத்தை அடைவர் என்பதில் எந்த சந்தேகமும் இல்லை அப்படின்னு இந்த ஸ்தோத்திரத்தோட பலஸ்ருத்தில சொல்லப்பட்டிருக்கு நம்ம ஸ்தோத்திரத்தை பார்க்கலாம் ஸ்ரீ ஸ்தோத்திரம் ஓம் அஸ்ய கணேஷ் மந்திர ौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्चन्दः सीताशक्तिः श्रीमद् हनुमान्कीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः ध्यानम् ध्यायेदाजानुबाहुं धृतशरदनुषं बद्धपद्मासनस्तं पीतं वासोवसानं नवकमलदलस्पर्दिनेत्रं प्रसन्नं वामाङ्कारुढसीता मुखकमलमिलल्लोचनं नीरधाभं नाणालङ्कारदीप्तम् ददतमुरुजटा रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनं ध्यात्वा रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूनजनुर्बाण पाणिं नक्तञ्चरान्तकं स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुती ग्राणं पातुमकत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिदिः पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातु, दिव्या पातु भुजौ भग्नीशकार्मुकः करौ सीतापतिः पातु हृदयंजित मद्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः उरु पातु रक्षः कुलविनाशकृत जानुनी सेतुकृत् पातु जङ्गे दशमुकान्तकः पादौ श्रीदः, पातु रामोऽकिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुस्सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्यो म न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्मुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे करस्ता सर्वसिद्धयः वज्रपञ्जरणामेदम् यो रामकवचम् स्मरेत् अव्याहताज्ञः सर्वत्र लभते जय मङ्गलम् आदिष्टवान् स्वप्ने राम रक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुध आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् त्रिलोकानां राम श्रीमांसनप्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ पलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतां नो रघूतमौ आतसज्जदनुषा विशुस्पृशा वक्षया शुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बलि पुरुषः पूर्णः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभ श्रीमान् अप्रमेय पराक्रमः इत्येतानि जपन्नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यै न ते संसारि नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्तं करुणानवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्दं दशरथतणयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाताय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरण शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयाळुर्नाण्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा श्रीरामदूतं शरणं पद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे कोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामम् श्रीरामं भूयो भूयो न माम्यहम् भर्जनम् भवबीजानाम् अर्जनम् सुखसम्पदाम् तर्जनम् यमदूतानाम् राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमु रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे वो राम मामुद्धर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीबुधकौशिकविरचितम् श्रीराम रक्षास्तोत्रम् सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम्